भजामि शम्भं सुखमा च हेतुं रुद्रं महशक्तिसमाङ्कुलाङ्गं च रौद्रात्मकं चारुहिमा सुशेखरं कालं गणेशं सुमुखाय शङ्करम् मृत्युञ्जययं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलं हिमां सुकोटिक्षविमादधानं भजामि पदमाद्वयमाद्यसंस्थितम् सर्वात्मकं कामः विना समूलं तं चन्द्रचूडं मणिपुरवासिनं चतुर्भुजं गानसमुद्रयाढ्यं पासं मृगाक्षं गुणसूत्रव्याप्तम् धरामयं तेजसमिन्दुकोटिं वायुं जलेसं गगनात्मकं परं भजामि रुद्रं कुललाकिनिगतं सर्वागयोगं जयदं सुरेश्वरम् सुखं महाभीमनयं पुराणं प्राणात्मकं ध्या यज्ञात्मकं कामनिवारणं गुरुं भजामि स्वेश्वरशङ्करं शिवम् भेदागमानामतिमूलदेशं तदुद्भमं भद्रहितं परापरं कालान्तकं ब्रह्म सनातनमप्रियं भजामि शम्भं गगनाधिरूढम् शिवागमं शाब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहे स्थितिं न ज्ञानकरं करालं भजामि शम्भं प्रकृतेश्वरं हरम् छायाकरं योगकरं सुखेन्द्रं मतं महामात्कुलोत्सवाढ्यं योगीश्वरं योगकलानिधिर्विधिं विधानवक्तारमहं भजामि हेमाचलालङ्कृतशुद्धवेषं भजामि भजामिकान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलम् स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्या मया वादभिमादिनं भजे स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्या मया वादविभाविनं भजे भवप्रियं प्रकलाधररं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानाप्रियं ज्ञानगम्भेरजोगं भाग्यास्पदं भाग्यसमं सुलक्षणम् शूलायुधं शूर्लविभूषिताङ्गं श्रीशङ्करं मोक्षफलप्रियं भजे नमो नमो रुद्रगणेभ्य एवं मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते ब्रह्मा त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमाध्यगामिनं महाविपदुःखविनाशबीजम् प्रज्ञादयः कान्तिकरं भजामि पुरान्तकं पूर्णशरीरिणं गुरुम् अस्मारी माद्यं दिविदो सघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करास्थं स्थितिं क्रियाजोगनियोजनं भवं भावात्मकं भद्रशरीरिणं शिवम् भजामि पञ्चाननमकर्कवर्णम् मायामयं पङ्कजदामकोमलं देव्यापिनं दन्दधरं हरेश्वरम् द्विपाक्षकं चाक्षरबीज त्रिपाद्महुलं त्रिगुणं भजामि विद्याधरं वेदविदानकार्यं कायागतं नीतिनिना नित्यं चतुर्वर्गफलादिमूलम् वेदादिसूत्रं प्रणमामि योगं वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगसुधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहम् गता गतम गम यगम गम यबावम समुल्लसत कोटिकला वतं सम भावात सुखा सुखम भजाम भारगम प्रथमा रुणा प्रभम बिन्दुस्वरूपं परिवादवादिनं मद्याह्नं सूर्यायुतं सन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं कुम्भापहंसृनिकुम्भगातिनम्

नमो भव छिन्न पते नमो नमो फलाय प्रकृति प्रकृतिग्रहाय गुणात्मने सीधिकोगिने नमः प्रसिद्धाय दयातुराय वाञ्छा फलोत्साहविवर्धनाय ते शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणि धर्कराब्जै वर्धमानं ते सर्गम् विषमरणात मृत्युपूज्य जनेश विधगणपति पूजये भावयामि विविध गणपति पूजये भावयामि ओ त्रयम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृतोर मोक्षीयमामृतम् ओ